नमस्कार, लोकपतिष्ठमा छौँ हामी। पुरुषोत्तम मास महात्म्य पाठ पारायण गरिरहेका छौँ। मलमासको यो महिनामा आज हामी 25औं अध्याय पाठ गर्दैछौँ। आउनुहोस् सुरुवात गरौँ। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम अथ पुरुषोत्तम व्रत उद्यापन विधि आख्यः पंचविंशोऽध्यायः। दृढ़धन्वोवाच अथ सम्यक् वद ब्रह्मन् उद्यापन विधिं मुने पुरुषोत्तममासीय प्रतिनां कृपया नृणां। वाल्मीकिरुवाच समासतः प्रवक्ष्यामि मासे श्री पुरुषोत्तमे उद्यापन विधिं सम्यग् व्रत संपूर्ण हेतवे कृष्णपक्षे चतुर्दश्यां नवव्यां पुरुषोत्तमे अष्टम्यां वास्य कर्तव्यम् उद्यापनमुदीरितं यथा लब्धोपहारेण मासे श्री पुरुषोत्तमे पुण्येऽस्मिन् प्रातरुत्थाय कृत्वा पौर्वाण्डिकीं क्रियां समाहितमना भूत्वा त्रिंशद् विप्रान् निमन्त्रयत् सपत्नीकान् सदाचारान् विष्णुभक्तिपरायणान् यथाशक्त्याथवा सप्त पंचवित्तानुसारतः ततो मध्याह्न समये दृढमानेन भूपते तदर्धेन निजशक्त्यनुसारतः पंचधान्येन कुर्वीत सर्वतो भद्रमुत्तमं। चत्वारः कलशः स्थाप्य हैमा राजतः सुवाः ताम्रा वा मृण्मया शुद्धा अव्रणा मण्डलोपरि चतुर्दिक्षु चतुर्व्यूह प्रीयते श्रीफलान्विताः सद्वस्त्रवेष्टिता नागवल्ली दलसमन्विताः वासुदेवं हलधरं प्रद्युम्नं देवमुत्तमम् अनिरुद्धं चतुर्ष्वेवं स्थापयेत् कलशेषु च पुरुषोत्तमव्रतारम्भे स्थापितं पुरुषोत्तमं सराधं देवदेवेशं कलशेन समन्वितं तथा आनीय तन्मध्ये मण्डलोपरि विन्यसेत् आचार्यं वैष्णवं कृत्वा वेदवेदाङ्गपारगं विप्राश्चत्वार एवात्र वरणीया जपार्थिना द्वे द्वे वस्त्रे च दातव्ये हस्तमुद्रादिसंयुते आचार्यं समलङ्कृत्य वस्त्रभूषादिभिर्मुदा ततो देहविशुद्ध्यर्थं प्रायश्चित्तं समाचरित ततः पूर्वोक्त विधिना पूजा कार्या सहस्त्रिया चतुर्व्यूह जपः कार्यो वृतैः विप्रैः चतुर्विधैः चतुर्दिक्षु प्रकर्तव्या दीपाश्चत्वार उद्धृताः अर्घ्यदानं ततः कार्यं नारिकेलादिभिः क्रमात् पंचरत्न समायुक्तैर्जानुभ्यां सक्तभूतलः स्वपाणिपुष्टमध्यस्थैर्यथा लब्धैः फलैः शुभैः श्रद्धा भक्ति समायुक्तः सपत्नीको मुदान्वितः अर्घ्यं दद्यात् प्ररिष्टेन मनसा श्रीहरिं स्मरन् अथ अर्घ्यमन्त्रः देवदेव नमस्तुभ्यं पुराण पुरुषोत्तम गृहाणार्घ्यं मया दत्तं राधया सहितो हरे वन्दे नवघनश्यामं द्विभुजं मुरलीधरं पीताम्बरधरं देवं सराधं पुरुषोत्तमम् इति एवं भक्त्या यो लाइन फेरी एवं भक्त्या हरिं नत्वा सराधं पुरुषोत्तमं चतुर्थ्यन्तैर्नाम मन्त्रैर्तिलहोमं चकारयेत् ततस्तदन्ते तन्मन्त्रैः कार्ये तर्पणमार्जने निराजयेत् ततो देवं सराधं पुरुषोत्तमम् अथ नीराजनमन्त्रः नीराजयामि देवेशम् इन्दीवरदलच्छविं राधिकारमणं प्रेम्णा कोटिकन्दर्पसुन्दरम् इति अथ ध्यानम् ओम अंतर्ज्योतिरनन्तरत्नचरिते सिंहासने संस्थितं वंशीनादविमोहितव्रजवधू वृन्दावने सुन्दरं ध्यायेद् राधिकया सकौस्तुभमणिप्रद्योतितोरस्थलं राजद्रत्नकिरीटकुण्डलधरं प्रत्यग्रपीताम्बरम् इति ततः पुष्पाञ्जलिं दत्त्वा राधिका सहिते हरौ नमस्कारं प्रकुर्वीत साष्टाङ्गं गृहिणीयुतः नौमि नित्यं घनश्यामं पीतवास समच्युतं श्रीवत्सवासितो रस्कं राधिका सहितं हरिम् इति पूर्णपात्रं ततो दद्यात् ब्राह्मणे सहिरण्यकम् आचार्याय ततो दद्यात् दक्षिणां विपुलां मुदा आचार्यं तो सैदभक्त्या वस्त्रैराभरणैरपि सपत्नीकं ततो दद्यात् ऋत्विग्भ्यो दक्षिणां परां धेनुरेका प्रदातव्या सुशीला च पयस्विनी सचैला च सवत्सा च घण्टाभरणभूषिता ताम्रपृष्ठी हेमशृङ्गी सौरौप्यखुरभूषिता धृतपात्रं ततो दद्यात् तिलपात्रं तथैव च उमामहेश्वरं दद्यात् दम्पत्योः परिधायकं पदमष्टविधं दद्यादुपानदयुगलं तथा श्रीमद्भागवतं दद्यात् वैष्णवाय द्विजन्मने
शक्तिश्चिन्न विलम्बेत चलमायुर्विचारयन् श्रीमद्भागवतं साक्षात् भगवद्रूपमद्भुतं यो दद्यात् वैष्णवायैव पंडिताय द्विजन्मने सकोटिकुलमुद्धृत्य ह्यप्सरो गणसेवितः विमानमधिरुह्यैति गोलोकं योगी दुर्लभं कन्यादान सहस्राणि वाजपेय शतानि च सधान्यक्षेत्रदानानि तुलादानानि यानि च महादानानि यान्यस्थौ छन्दोदानानि यानि च श्रीभागवतदानस्य कलाम्नार्हन्ति षोडशीं तस्माद्यत्नेन तद्देयं वैष्णवाय द्विजन्मने शम्भुस्य वस्त्रपूषाभिर्हेम सिंहासनस्थितं कांस्यानि सम्पुटान्येव त्रिंशद्देयानि सर्वथा त्रिंशत् अपूपैश्च मध्ये सम्पूरितानि च प्रत्यपूपं तु यावन्ति छिद्राणि पृथिवीपते तावद्वर्षसहस्राणि वैकुण्ठे वसते नरः ततः प्रयाति गोलोकं निर्गुणं योगी दुर्लभं तद्गत्वा न निवर्तन्ते ज्योतिर्धाम सनातनं सार्धप्रस्थद्वयं कांस्य सम्पुटं परिकीर्तितं निर्धनेन यथा शैक्यैः तत्कार्यं व्रतपूर्तये अथवा पूपसामग्रीम् अपक्वां सफलां परां तत्राधाय प्रदेयं तत्पुरुषोत्तमप्रीतये निमन्त्रितानां विप्राणां सस्त्रीकाणां नराधिप संकल्पं च प्रकुर्वीत पुरुषोत्तमसन्निधौ अथ प्रार्थना श्रीकृष्ण जगदाधार जगदानन्ददायक ऐहिकामुस्मिकान् कामान् निखिलान् पुरयासु मे इति सम्प्रार्थ्य गोविन्दं भोजयेद् ब्राह्मणान् मुदा सपत्नीकान् सदाचारान् संस्मरन् पुरुषोत्तमं संपूज्य विधिवत् भक्त्या भोजयेत् घृतपायसैः विप्ररूपं हरिं स्मृत्वा स्त्रीरूपां राधिकां स्मरन् भोजनस्य तु संकल्पम् आचरेद् विधिना व्रती द्राक्षाभिः कदलीभिश्च चूतैश्च विविधैरपि घृतपाचितपक्वान्नैः शुभैश्च मासकैर्वटैः शर्करा घृतपूपैश्च फाडितैः खण्डमण्डकैः उर्वारुकर्कटी शाखैः आद्रकैश्च सुनिम्बुकैः अन्यैश्च विविधैः शाकैः आम्रैः पक्वैः पृथक् पृथक् चतुर्धा भोजनैरेव षड्रसैः सह संगतैः वासितान् गोरसांस्तत्र परिवेश्य मृदुब्रुवन् इदं स्वादु मुदा भोज्यं भवदर्थे प्रकल्पितं याच्यतां रोचते ब्रह्मन् यन्मया पाचितं प्रभो धन्योऽस्म्यनुगृहीतोऽस्मि जातं मे जन्म सार्थकं भोजयित्वा मुदा विप्रान्देयास्ताम्बूलदक्षिणाः ऐलालवंग कर्पूर नागवल्ली दलानि च कस्तूरी च मुरामांसी चूर्णं च खादिरं शुभम् एतैश्च मिलितैर्देयं ताम्बूलं भगवत्प्रियं तस्मादेवं विधायैव देयं ताम्बूलमादरात् ताम्बूलं यो द्विजाग्र्याय एवं कृत्वा प्रयच्छति शुभगश्च भवेदत्र परत्रामृतभुग् भवेत् परितोष्य सपत्नीकान् हस्ते दद्यात् च मोदकान् पत्नीभ्यो वैष्णवीर्दद्यात् अलङ्कृत्य विधानतः आसीमान्तमनुव्रज्य ब्राह्मणास्तान् विसर्जयेत् मन्त्रहीनेति मन्त्रेण क्षमाप्य पुरुषोत्तमं यस्य स्मृत्येति मन्त्रेण नमस्कृत्य जनार्दनं यदूनं तत्तु सम्पूर्णं विधाय विचरेत् सुखम् अन्नं विभज्य भूतेभ्यो यथा भागमकुत्सयन् भुञ्जीत स्वजनैः सार्धं मिथ्यावादविवर्जितः दर्शस्य दिवसे प्राप्ते कुर्यात् जागरणं निशि राधिका सहितं हैमं पूजयेत् पुरुषोत्तमं पूजान्ते च नमस्कृत्य सपत्नीको मुदान्वितः व्रती विसर्जयेद्देवं सराधं पुरुषोत्तमम् आचार्याय ततो दद्यात् उपहारं समूर्तिकम् अन्नदानं यथा योग्यं दद्यात् शिक्षानुसारतः येन केनाप्युपायेन व्रतमेतत् समाचरेत् कुर्यात् च परया भक्त्या दानं वित्तानुसारतः नारीवाथ नरो वापि व्रतमेतत् समाचरेत् दुःखदारिद्र्यदौर्भाग्यं नाप्नुयात् जन्म जन्मनि ये कुर्वन्ति न जनालोके नानापूर्णमनोरथाः विमानान्यधिरोह्यैव यान्ति वैकुण्ठमुत्तमं श्रीनारायण उवाच इत्थं यो विधिमवलम्ब्य चर्करीति श्रीकृष्ण प्रियतममासमादरेण गोलोकं व्रजति विधूय पापराशिं चात्रत्यं सुखमनुभूय पूर्वपुंभिः इति श्रीबृहन्नारदीयपुराणे श्रीपुरुषोत्तममासमाहात्म्ये नारायण नारद संवादे दृढधनुवोपाख्याने पुरुषोत्तमव्रत उद्यापन विधि कथनं नाम पंचविंशोऽध्यायः सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् ओम्।